शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे वागीसाद्यासु मनसः सर्वार्धानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तं नमामि गजाननं शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात् ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं गोष्पदीकृतवारासिं असकीकृतराक्षसं रामाय नमः मालारत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीसम् अक्षहन्तारं वन्दे लङ्काभयङ्करम् आमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि वैदेही सहितं सुरद्रमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामलं वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोः वायव्यादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोज कोमलरुचिं रामं भजे श्यामलं माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं देवं नैव जाने न जाने नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः श्रीगुरुभ्यो नमः हरिः ओम् स्निग्धगम्भीरघोरेण स्यन्दनेनोपयान् प्रभुः अयोध्यां भरतक्षिप्रं प्रविवेश महायशाः बिडालोलूकचरिताम् आलीन नरवानरां तिमिराभ्याहतां कालीम् अप्रकाशां निशामिव राहुशत्रोः प्रियां पत्नीं श्रिया प्रज्वलतप्रभां ग्रहणेभ्युत्थितेनैकां रोहिणीमिव पीडिताम् अल्पोष्णक्षुब्धसलिलां घर्मोत्तप्त विहङ्गमां लीन मीनझषग्राहां कृशां गिरिनदीमिव विधूमामिव हेमाभाम् अध्वर्याग्नेः समुत्थितां हविरभ्युक्षितां पश्चात् शिखां विप्रलयं गतां विध्वस्तकवचां रुग्ण गजवाजिरथस्ध्वजां हतप्रवीरामापन्नां च मूमिव महाहवे सफेनां सस्वनां भूत्वा सागरस्य समुत्थितां प्रशान्तमारुतोद्धूतां जलोर्मिमिव निस्वनां त्यक्तां यज्ञायुधैः सर्वैः अभिरूपैश्च याजकैः सुत्याकाले विनिर्वृत्ते वेदिं गतरमामिव गोष्ठमध्ये स्थितामार्ताम् आचरन्तीं तृणं नवं गोवृषेण परित्यक्तां गवां पत्नीमिवोत्सुकां प्रभाकराद्यैः सुस्निग्धैः प्रज्वलद्भिरिवोत्तमैः वियुक्तां मणिभिर्जात्यैः नवां मुक्तावलीमिव सहसा चलितां स्थानात् महीं पुण्यक्षयाद्गतां संहृतद्युतिविस्तारां तारामिव दिवच्युतां पुष्पवद्दां वसन्तां ते मत्तभ्रमरनादितां द्रुतदावाग्निविप्लुष्टां क्लान्तां वनलतामिव सम्मूढनिगमां स्तब्धां संक्षिप्तविपनापनां प्रच्छन्नशशि नक्षत्रां ध्यामिवाम्बुधैर्वृतां
क्षीणपानोत्तमैर्भिन्नैः सरावैरभिसंवृताम् हतशौण्डामिवाकाशे पानभूमिम संस्कृताम् वृक्ष्णभूमितलां निम्नां वृक्ष्णपात्रैः समावृताम् उपयुक्तोदकां भग्नां प्रपां निपतितामिव विपुलां विततां चैव युक्तपाशां तरस्विनां भूमौ बाणैर्विनिष्कृतां पतितां ज्यामिवायुधां सहसा युद्धशौण्डेन हयारोहेण वाहितां निहतां वृधिसैन्येन बडबामिव पातिताम् शुष्कतोयां महामत्स्यैः कूर्मैश्च बहुभिर्वृतां प्रभिन्नतटविस्तीर्णां वापीमिव हृतोत्पलां पुरुषस्य प्रहृष्टस्य प्रतिषिद्धानुलेपनां सन्तप्तामिव शोकेन गात्रयष्टिमभूषणां प्रावृष्टिप्रविगाढायां प्रविष्टस्याभ्रमण्डलं प्रच्छन्नां नीलजीमूतैः भास्करस्य प्रभामिव भरतस्तु रथस्थः सन्न श्रीमान् दशरथात्मजः वाहयन्तं रथश्रेष्ठं सारथिं वाक्यमब्रवीत् किन्नु कल्वद्यगम्भीरो मूर्छितो न निशम्यते यथा पुरमयोध्यायां गीतवादित्रनिस्वनः वारुणीमद गन्धश्च माल्यगन्धश्च मूर्छितः चन्दनागरुगन्धश्च न प्रवाति समन्ततः यानप्रवरघोषश्च स्निग्धश्च हयनिस्वनः प्रमत्तगजनादश्च महांश्च रथनिस्वनः एदानीं श्रूयते पुर्याम् अस्यां रामे विवासिते चन्दनागरुगन्धांश्च महार्हाश्च नवस्रजः यते हि रामे तरुणा सन्ताप्तानोपभुञ्जते बहिर्यात्रान्न गच्छन्ति चित्रमाल्यधरा नराः नोत्सवाः सम्प्रवर्तन्ते रामशोकार्दिते पुरे सहमानं मम भ्राता पुरस्यास्य द्युतिर्गता न हि राजत्यनोध्येयं सासारेवार्जुनीक्षप कदा नु खलु मे भ्राता महोत्सव इवागतः जनयिष्यत्ययोध्यायां हर्षं ग्रीष्म इवाम्बुदः तरुणैश्चारुवेशैश्च नरैरुन्नतगामिभिः सम्पतद्भिरयोध्यायां नाभिभान्ति महापथाः एवं बहुविधं जल्पन् विवेश वसतिं पितुः तेन हीनां नरेन्द्रेण सिंहहीनां गुहामिव तथा तदन्तः पुरमुज्झितप्रभं सुरैरिवोत्कृष्टमभास्करं दिवं निरीक्ष्य पर्वन्तु विवक्तमात्मवान् मुमोच बाष्पं भरतः सुधिक्खितः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 14-शततमः सर्गः। एतत्फलं रामचन्द्रार्पणमस्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी। देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः। अपुत्राः पुत्रिणः सन्तु पौत्रिणः। अधनाः सदनाः सन्तु जीवन्तु शरदां शतं। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं। शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः। मङ्गलं कौसलेन्द्राय महनीय गुणाब्धये चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं। वेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं। विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलं। पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलं। त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोदाराय मङ्गलं। सौमित्रिणा च जानक्या चापबाणासिधारिणे संसेव्या सदा भक्त्या स्वामिने मम मङ्गलं। दण्डकारण्यवासाय खण्डितामरशत्रवे गृध्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलं। सादरं सबरीदत्ता फलमूलाभिलाषिने
सौलभ्यपरिपूर्णाय सत्त्वोद्रिक्ताय मङ्गलं हनुमत्समवेताय हरीशाभीष्टदायिने वालिप्रमथनायास्तु महाधीराय मङ्गलं श्रीमते रघुवीराय सेतुल्लङ्घितसिन्धवे जतराक्षसराजाय रणधीराय मङ्गलम् आसाद्य नगरीं दिव्यामभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलं मङ्गलाशासनपरैः मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेत् समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीराघवनमोऽस्तुते आत्मा त्वं क्षितिजामतिः प्राणाः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयो प्रदक्षिणविधिस्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं रामास्तुते पूजनम् एतत्फलं रामचन्द्रार्पणमस्तु सर्वे जनाः सुखिनो भवन्तु సమస్త సన్మంగళాని భవంతు. మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. హరి ఓం.